तदर्थं डॉक्टर महादेव प्रसाद मेहता महोदयाः सम्प्रार्थ्यन्ते ते स्ववचोभिः अस्मान् आप्लावयन्तु इति। सत्यं विज्ञानमानन्दं पूर्णब्रह्म सनातनं परमं पुरुषं वन्दे श्रीमद्वारवतीश्वरं। नमः सभाभ्यः सभापतिभ्यश्च। श्री सोमनाथ संस्कृत विश्वविद्यालय एवंच संस्कृत भारती गिर सोमनाथ इत्यनयोः संयुक्त उपक्रमेण संस्कृत संभाषण वर्ग अभियानस्य संपूर्ति समारोहे तथा च संस्कृत सप्ताह उत्सवस्य उद्घाटने अस्माकं सर्वेषां मध्ये समुपस्थिताः विराजमानाः परमश्रद्धेयाः श्री सुकांत कुमार सेनापति गुरुचरणाः कुलपतयः, अस्माकं मध्ये 24 होरापर्यन्तं कया रीत्या संस्कृतस्य संवर्धनं भवेत् इति चिन्तनं कुर्वन्ति तादृशाः संस्कृतपरिव्राजकाः अखिल भारतीय संगठन मंत्री रूपेण संप्राप्ताः श्री दिनेश कामत महोदयाः, सौराष्ट्र प्रान्तस्य दायित्वं यस्य हस्ते वर्तते वा यस्य कार्यक्रमे सौराष्ट्र प्रान्तस्य मन्त्रीरूपेण संलब्धाः मम अग्रजाः श्री पंकज त्रिवेदी महोदयाः एवं अस्माकं सर्वेषां प्रियाः सुहृदाः कुलसचिवरूपेण संप्राप्ताः अस्माकं ललित कुमार पटेल महोदयाः, विशेष गुरुचरणाः अस्माकं गुरवः नरेंद्र भाई पंड्या महाभागाः, विनोद कुमार झा महाभागाः, भगिन्या बांधवा छात्र बांधवाश्च। प्राय जना विचारयन्ति साम्प्रत समये संस्कृत शिबिराणां का आवश्यकता वर्तते। तेषां कृते प्रत्युत्तरं यत् संस्कृत माध्यमेन संस्कृति पुनरुत्थानं चरित्र निर्माणं च कर्तुं शक्यते। संस्कृत वाङ्मये प्रत्येकं पदे सुलिखिताः गाथाः, उच्चतमा जीवनशैली, प्रज्ञाकथाश्च प्राप्नुयुः। यदि वयं धर्मग्रन्थान् सम्यक् रूपेण मूलरूपेण विशेषरूपेण च ज्ञातुम् इच्छामः तर्हि अस्माकं सर्वेषां कृते संस्कृतस्य अध्ययनम् आवश्यकम्। वयं संस्कृतसमुपासकाः संस्कृतप्रचाराय संस्कृतसंरक्षणार्थं वयं नगरं प्रति गच्छामः। तस्मिन् काले जनाः कथयन्ति वयं संस्कृतं न अधीतवन्तः, तेभ्यः शिबिराणां योजना वरीवर्ति। अस्माकं यदि भवन्तः प्रौढाः, यदि भवन्तः बालाः, यदि भवन्तः युवकाः, यदि भवन्तः अशिक्षिताः, तेषां कृते, प्रौढानां कृते, बालकानां कृते, युवकानां कृते, अशिक्षितानां कृते श्री सोमनाथ संस्कृत विश्वविद्यालय रूपेण साक्षात् ज्ञानधारा संस्कृतधारा प्रवहति अस्माकं नगरे इति अस्माकं सौभाग्यमेव। ये संस्कृतज्ञाः सन्ति तेषां कृते संस्कृति संलग्नानां संस्कृत छात्राणां कथावाचकानां सर्वेषां कृते संस्कृत रक्षणम् अस्माकं दायित्वम्। प्रौढशिक्षायाः उल्लेखो ऋग्वेदे प्राप्यते। यथा अंगीरसः बृहस्पति श्रद्धा अंगीरो स्वमाता पितरो पाठितवान् आसीत्। यथा स्मृत्यामपि लिखितं वर्तते यत् अध्यापयामास पितॄन् शिशुरांगिरसः पुत्रका इति होवाच इति प्रसिद्धम्। तथापि वयं संस्कृतज्ञाः चेत्
एकम् अस्माकं मुख्य सारस्वत अतिथिरूपेण सम्प्राप्ताः कर्णाटकप्रदेशस्य परिव्राजकाः चेत् कर्णाटकं प्रदेशम् अवलम्ब्य किञ्चित् वक्तुम् इच्छामि। संस्कृतस्य एकेन श्लोकेन किं भवितुम् अर्हति इति ब्रूहि मम प्रवचनस्य समापनं भविष्यति। अहम् एकस्याः स्त्रियाः चरित्रचित्रं प्रस्तौमि। सर्वे प्रायः जानन्ति तस्याः संज्ञा सालुमरदा थिमक्का इति वृक्षमाता रूपेण सर्वे जानन्ति वा न? थिमक्का सालुमरदा थिमक्का गतवर्षे 19-उत्तर-2000 पद्मश्री इति पुरस्कारः प्राप्तः। वृक्षमाता रूपेण सर्वे जानन्ति तस्याः संज्ञां। कर्णाटकप्रदेशे हुलिकल इति लघुग्रामस्य चिकय्या नामकपुरुषेण साकं सा विवाहिता। बहूनि वर्षाणि व्यतीतानि तथापि सन्तति न प्राप्ता। यदा सन्तति न प्राप्ता तस्मिन् काले विचारयन्ति कया रीत्या वयं मुक्ता भविष्यामः, विना प्रजया किं मुक्ति भविष्यति? अनेकाः प्रश्नाः उत्पन्नाः सञ्जाताः। तदर्थं सा दुःखिता व्याकुला च आसीत्। कर्णाटकप्रदेशे एका लोकोक्ति वर्तते, एका लोकावार्ता वर्तते। सा शिवभक्ता। श्रावणमासः वरिवर्ति सम्प्रति। श्रावणमासे तेषां तस्याः स्मरणं भवेत्, तदर्थमेव विषयं प्रस्तुतयामि वा प्रस्तौमि। सा शिवभक्ता। शिवकथां श्रोतुं सा गता। तस्मिन् काले शिवपुराणे उमासंहितायाः एकेन श्लोकेन तस्याः जीवनं परिवर्तनं जातम्। संस्कृतश्लोकः नकारात्मकं रूपमपि सकारात्मकं रूपं प्रददाति। संस्कृतश्लोकस्य तादृशं योगदानम् अस्माकं सर्वेषां जीवनं कया रीत्या सकारात्मकं भवेत् तादृशं योगदानं संस्कृतश्लोकस्य तादृशं योगदानं तदनन्तरं संस्कृतश्लोकेन तस्याः जीवनं परिवर्तनं जातं। नकारात्मकविचाराः प्रायः रोगान् जनयन्ति। कया रीत्या तेषां लक्षणम् ईर्षा, तेषां लक्षणं द्वेष, तेषां लक्षणम् आत्मनिन्दा, तेषां लक्षणं निराशा। सर्वेषां जीवने किमपि अभावः अस्ति एव। कदाचित् धनस्य अभावः, कदाचित् आदरस्य अभावः, कदाचित् पुत्रकानाम् अभावः, किमपि रूपेण अभावः वर्तते एव। कारणं वयं न पूर्णाः, पूर्णः पुरुषोत्तम एव। उमासंहितायाः श्लोकेऽस्मिन् प्रतिपादितं यत् अतीतान् आगतान् सर्वान् पितृवंशास्तु तारयेत्, कान्तारे वृक्षरोपीय तस्मात् वृक्षांस्तु रोपयेत्। वृक्षाणां रोपणेन अतीतानाम् आगतानां पितॄणां मोक्षो भवति इति श्रुत्वा प्रायः पुराणाचार्याः सन्ति। पुराणे वराहपुराणे अपि श्लोकः वर्तते यत् अश्वत्थमेकं पिचुमन्दमेकं न्यग्रोधमेकं चचपुष्पजातिः द्वे द्वे तथा दाडिममातुलिङ्गे पंचाम्रवापि नरकं न याति। ये जनाः 15 वृक्षाणां रोपणं कुर्वन्ति तेषां जीवने नरकं न यान्ति, ते जनाः नरकं न प्राप्नुवन्ति इति श्रुत्वा संकल्पः कृतः वृक्षारोपणस्य। संकल्पकृतः तत् हल्दीलाल कुदूर राजमार्गस्य कदाचित् अस्ति वा न? परिव्राजकाचार्याः तत्र हल्दीलाल कुदूर मार्गस्य उभयतः पार्श्वे 8,000 वृक्षाः रोपिताः आसन्, वर्धिता। तदनन्तरम् अनेकदेशेभ्यः सन्मानं प्राप्तम्। अन्ते
ભારત સર્વકાર પક્ષતઃ 19-उत्तर-2000 पद्मश्री इति पुरस्कारः प्राप्तः। विशेष वक्तुं न शक्नोमि। संस्कृतस्य श्लोकस्य प्रभावः परिणामश्च किम् एक संस्कृतस्य एकेन श्लोकेन किं भवितुम् अर्हति इति उद्धरणं सम्प्राप्तं। विशेष धैर्यपूर्वक भवद्भिः मदीय प्रवचनं श्रुतं तेषां कृते सर्वेषां कृतज्ञतां ज्ञापयामि। अन्ते समापयेत् इति लौकिक न्यायेन उत्तरीयं सरति शनै शनै अस्थिर अभवं शनै शनै चलचित्रस्य गीतमस्ति। उत्तरीयं सरति शनै शनै अस्थिर अभवं शनै शनै तव उत्तरीयं हृदयं नीतम् आहा। जयतु संस्कृतम्।